याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतं दुदीरयेत् दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मधरणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धो प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्ष्यात्मकं स्तोत्रं लिखित्वा भूजपत्रके दधाति यः करे तस्य वसगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधिते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतं दुदीरयेत् दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मधरणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धो प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्ष्यात्मकं स्तोत्रं लिखित्वा भूजपत्रके दधाति यः करे तस्य वसगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधिते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतं दुदीरयेत् दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मधरणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धो प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्ष्यात्मकं स्तोत्रं लिखित्वा भूजपत्रके दधाति यः करे तस्य वसगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधिते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतं दुदीरयेत् दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मधरणिः पातु वदनं वेदवाहनः
जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धो प्रभाकरं पातु वक्ष्यः पातु जनप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्ष्यात्मकं स्तोत्रं लिखित्वा भूजपत्रके दधाति यः करे तस्य वसगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधिते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतं दुदीरयेत् दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धो प्रभाकरं पातु वक्ष्यः पातु जनप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्ष्यात्मकं स्तोत्रं लिखित्वा भूजपत्रके दधाति यः करे तस्य वसगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधिते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतं दुदीरयेत् दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धो प्रभाकरं पातु वक्ष्यः पातु जनप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्ष्यात्मकं स्तोत्रं लिखित्वा भूजपत्रके दधाति यः करे तस्य वसगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधिते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतं दुदीरयेत् दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धो प्रभाकरं पातु वक्ष्यः पातु जनप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्ष्यात्मकं स्तोत्रं लिखित्वा भूजपत्रके दधाति यः करे तस्य वसगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधिते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीर आरोग्यदं दिव्यं
सर्वसौभाग्यदायकम् दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणं स्तोत्रमेतं दुदीरयेत् दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणं स्तोत्रमेतो दुदीरयेत् शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मधरणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धो प्रभाकरं पातु वक्ष्यः पातु जनप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्ष्यात्मकं स्तोत्रं लिखित्वा भूजपत्रके दधाति यः करे तस्य वसगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधिते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतं दुदीरयेत् दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतो दुदीरयेत् शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मधरणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धो प्रभाकरं पातु वक्ष्यः पातु जनप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्ष्यात्मकं स्तोत्रं लिखित्वा भूजपत्रके दधाति यः करे तस्य वसगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधिते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतं दुदीरयेत् दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतो दुदीरयेत् शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मधरणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धो प्रभाकरं पातु वक्ष्यः पातु जनप्रियः पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्ष्यात्मकं स्तोत्रं लिखित्वा भूजपत्रके दधाति यः करे तस्य वसगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधिते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीर आरोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतं दुदीरयेत् दैदीप्यमानं मकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतो दुदीरयेत् शिरो मे भास्करः पातु ललाटे मे मितद्युतिः नेत्रे दिन्मणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मधरणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः स्कन्धो प्रभाकरं पातु वक्ष्यः पातु जनप्रियः
पातु पादो द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्ष्यात्मकं स्तोत्रं लिखित्वा भूयपत्रके दधाति यः करे तस्य वसगः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधिते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति।